परमजी शक्तितः 2024 अगस्त्मासः सफलः अभवत्। अत एव मासिकं परम निवेदनः। पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9। परम जी, अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। अगस्त मासे मम कृते च पृथिव्याः कृते लाभप्रदं कृत्वा। अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकधनम् आगच्छति, न्यूनः व्ययः तत्कुरु। धनस्य सम्यक् उपयोगः करणीयः। पृथिव्याः प्रचारः अहम् अपि व्ययं करिष्यामि। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सन्मुखे च सर्वदा विनयशील भविष्यति। तथा च पृथिव्याः कृते समयं गृह्णामि। चार्टर्ड अकाउण्टण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पृथिव्याः कक्षायां भागं गृह्णात्। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। अगस्त मासे यत् पत्र करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अतीव उत्तमः पृथिव्याः अभियानकः भवितुम् इच्छामि। अस्माभिः परमजीस्य प्राणिनः अन्वेष्टव्याः। मिशन समृद्धि पृथिव्याः शक्ति अंतर्गत मम क्षेत्रस्य अन्तः सप्ताहे 1तः 10 घण्टापर्यन्तं जनानां कृते गुड्लक् पत्र कार्ड GLPC प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। पृथिव्याः शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः पृथिव्याः इत्यस्य प्रचारार्थ साहसं ददातु। पृथिव्याः इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पृथिव्याः कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। अगस्त मासे अस्मिन् वर्षा ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधक शक्तिः च वर्धते। अतिसार न स्यात्। वर्षाजन्यरोगाः न भवेयुः। यदि रोगाः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमे रविवासरे रोगनिवारण पृथिव्याः कक्षायां भागं गृह्णात्। मनः च मम कृते पृथिव्याः कृते सुखी कुरु। अहं नित्यं परमयोगं करिष्यामि। प्रतिदिनं 3 वारं परमयोगं च 3 वारं वा अधिकवारं विशेष परमयोगं च करिष्यामि। सद्बुद्धिं वर्धयन्तु। सम्यक् शीघ्र च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवन्तु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पृथिव्याः सार्वजनिककार्यमपि कर्तव्यम्। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। अगस्त मासे पृथिव्याः इत्यस्य तार्किक प्रचारार्थ विशेष बुद्धिशक्ति च ददातु। अहं जनान् वक्ष्यामि, तेषाम् ईश्वरं धर्म प्रति विश्वासं कुर्वन् भवः। परन्तु पृथिव्याः इत्यस्य शक्तिना यत्किमपि लम्बितं कार्यं सम्पन्नं भविष्यति। व्याधितः मुक्तिं प्राप्स्यति। आयस्य वृद्धिः च भविष्यति। दैनिकं च साप्ताहिकम् ऑनलाइन पृथिव्याः कक्षा पृथिव्याः THF अथवा अन्य शाखा चेनलेषु पृथिव्याः कक्षायां भागं गृह्णात्। सम्पूर्ण देशे च विश्वे विपत्तो वसन्तः जनानां कृते
गुड्लक पप्रकाळ अर्पयिष्यामि। पप्र परम योगम च पाठयिष्यामि। अहम जनान् पृथ्वीवाय इत्यस्य त्रीणि महान् सूत्राणि वदन एव भविष्यति। एकं सत्य पृथ्वीवाय कार्याणि सम्पादयति। विश्वे एतादृशी विधिः नास्ति यस्मिन् पृथ्वीवाय शक्तिः कार्य न कृतवती। द्यो पात्रता प्रामाणिकता आज्ञापालन वीरता। हसन भव मां हसन भव। पृथ्वीवाय कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। त्रय जयघोष उपदेशं विना मोक्षः नास्ति। मम कुले शान्ति सुखं च भवतु। मया अनावश्यक क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति उत्तमाः भवन्ति। तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं संगति प्रदात्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धि ददातु। बालकान् सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। पृथ्वीवाय शिक्षयतु। अहं प्रतिदिनं कुशलं छात्रं परं निवेदनं पाठयिष्यामि। परम विद्यामंत्र दीक्षां च प्रदास्यामि। गृहे धनवृद्धि हेतु परम लक्ष्मी मंत्र दीक्षा अपि गृह्यामि। पृथ्वीवाय गर्भगीता पठिष्यति। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोष हरे। पनोति ग्रहाणां दुष्प्रभावः शत्रुस्य दुष्टदृष्टिः हानिकारक संगति प्रेतात्माः आर्थिक समस्याः दुर्घटना अग्निः भूकंपः आंधी तूफान प्राकृतिक आपदाः नकारात्मक विचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। इदम् उमरगामं PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषात् मुक्ति प्राप्तुं सहायकं भवति। गंभीरस्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं पृथ्वीवाय शक्तिना सहं पारं करिष्यामि। उमरगामे परमजीनां PDME शक्ति कुंभशक्ति इच्छापूर्तिशक्ति स्थापितः अस्ति। उमरगाम पृथ्वीवाय केन्द्र गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक पृथ्वीवाय शक्ति इच्छुक कट्टर पृथ्वीवाय कर्ता परमजी इत्यस्य आदेशानुसार निरंतरं यात्रां करिष्यति। परमजी भक्तिमा उमरगाम PDME वार्षिक यात्रा उमरगाम PDME केंद्र स्थापना दिवस अमावस्या बाधा निवारण एवं मासिक छात्र पृथ्वीवाय कक्षा अगस्त 4 रविवासर प्रातः 8 वादने उमरगाम पृथ्वीवाय केंद्र आगन्तु। मोबाइल +91 88 499 69887 सूचयिष्यति। जुलाई 16तः अगस्त 15 पर्यन्तं परमजी भक्तिमास। अस्मिन् भक्तिमासे उमरगाम PDME भ्रमणं कृत्वा विशेषशक्तिं प्राप्नुयाम्। भक्तिमासेषु आगत्य सर्वे पृथ्वीवाय ब्लैक डे माहात्म्यं श्रोष्यन्ति। यथायोग्यम् अहम् उमरगामे 12 दिनानि यावत् तिष्ठामि। पृथ्वीवाय शक्तिं च प्राप्स्यामि। अहं पृथ्वीवाय पंचांगे लिखितान् सर्वान् उत्सवान् वर्ग प्रेमेण आचरिष्यामि। मासिक शिवरात्रि अगस्त 2 परमजी भक्तिमास समाप्त तथा स्वतंत्रता दिवस पृथ्वीवाय कक्षा अगस्त 15 पृथ्वीवाय मुख्य केंद्र गोकुल नगर सूरत स्थापना दिन अगस्त 18 रक्षाबंधन अगस्त 19 जन्माष्टमी अगस्त 26 डॉक्टर अजित यूट्यूबे 2-3 मिनिट यावत् समयस्य वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान्। अहं तत् पश्यामि। जुलाई मासे भाविन कंसारा इत्यनेन महत्ता धूमधामेन परमजी शोभायात्रायाः आयोजनं कृतम्। भाविन पटेल व परमसेवक दलेन इत्यनेन सूरत रुस्तमपुरा SMC कम्युनिटी हॉल मध्ये
महता धूमधामेन गुरुपूर्णिमा P3Y शक्ति महोत्सव उत्सवः। अहं तस्मात् प्रेरणाम् अपि गृहीत्वा स्वक्षेत्रे P3Y शक्ति कार्यक्रमस्य आयोजनं करिष्यामि। अगस्त मासस्य प्रारब्ध परमजी भवद्भ्यः अर्पणं। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् अस्य मासिकस्य परम निवेदनस्य बहुधा प्रचारं करिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं करिष्यामि। परमजी आज्ञाम् अनुसरिष्यामि। वर्तमान समये अपेक्षया अधिकं सुखी, समृद्धं, शान्तं, स्वस्थं, आनन्दितं, शक्तिशाली, विनयशीलं, वीरं च कुरु। P3Y इत्यस्य शक्तीनां मम अगस्त मासः उत्तमः आसीत्। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल +918160711859 संपर्कं करिष्यामि। पप्रवादशः कामनापूरितमात्रं परमजी प्रतिधनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि अथवा परमजी प्रति 1 लीटरं जलं वा पुष्पं वा अर्पयामि। पप्रवा एकादशः इच्छा पूर्णा भवति तदा अहम् एकस्य व्यक्तिस्य कृते गुड्लक् पप्रकार्ड् इति प्रदास्यामि। एकस्य ऑनलाइन P3Y कक्षायां भागं गृह्यात्। P3Y वेबसाइट p3ythf.com इत्यत्र गत्वा मम चमत्कारिक P3Y अनुभवं वाट्सएप मध्ये 1-2 मिनिट् यावत् प्रेषयन्तु। P3Y परमज्ञान पत्रिका द्वितीयवर्षस्य 5 अंक P3Y शक्ति से अच्छा करियर हिंदी गुजराती वितरणं करिष्यामि। अहम् अस्याः पत्रिकायाः वार्षिक सदस्यतां द्वितीयवर्षस्य गृह्णामि इति मासिक परम निवेदनम् एवं तस्यं फलं परमजी भवद्भ्यः अर्पणम्।